गला की इफेक्ट। 8:22। 8:22 हो गए। अच्छा नहीं लगा। ओके, चलो। उल्टा। मैं भी बना बात बात। ना रोक जाओ, ना। सच बोल रहा। बोला। अब जब तक आप करो तब तक मैं फिर आटा गूंथती हूँ, ठीक चलो, है? एक मिनट पहले ये करो, आरती खत्म उसकी। चाय है ना? हाँ, चाय चाहिए मैं ये गाने बना रहे हैं। हाँ, 10 मिनट रुक जाओ। चलो, कोई बात वैसे भी नहीं। आरती है ना। चलो, कोई बात नहीं, रुको। वो भी इसका वाला दबा दे। कौन सा? वहाँ पर देख, एक बटन आएगा। पॉज वाला? हाँ। पॉज वाला दूँ? हाँ। हैं? चलो पर ये इधर इधर हो क्या रहा था? क्या बात है? अंदर कोशिश करते ये मिस्त्री this. नहीं, मैं इधर खड़ी हूँ। We are going to take this. पक्स। चलो। सबको दे दो। चलो चलो ऊपर। मैं इधर ठीक हूँ, फिर हाँ, चलो, आइए, बैठ जाओ। तू बैठो इस पर। खांसी और खांसी पुत्र आयो। मास्क भी चल रही है, मास्क भी चल रही है। बस करो बंद। पक्स। अब डेढ़ लाया और ऐसे तो लाइव। पक्स क्या शो ना फूल लेकर, चलो करो। उसको चेक करो सेटिंग, हाँ। गला यो। कोई बात नहीं। बोलो। चाय पिन छैन यति। अधिवेशन कुट्टु भाषण यमी किंकम कटली हित ताडन परिपीडन मरणागम समय उमया सह मम चेतसि यम शासन निवसन शिवशंकर शिवशंकर हर मे हर दुःखम अति दुर्नय चतुरेन्द्रि रिपुचंसरे दलिते पविकर्षकट्टु जल्पित खलग्रहण चलिते शिवया सह मम चेतसि शशि शेखर निवसन शिवशंकर शिवशंकर हर में हर दुरितम भजनम सुरजननम हल वचनम पुरहन धनुजानतक मदनातक रविजानतक भगवन गिरिजावार करुणाकर परमेश्वर बयहन शिव शंकर शिव कर्णन हर में हरि दुरितम शक्र शासन कृत शासन चतुर आश्रम विषये कलि वृद्धि बहुदुर्गः रूपी समये क्षत्रियवनितः शिशुदर्ह कंपित हृदय शिव शंकर शिव शंकर हर में हर दुरितम बहुसौम्भम विविध माये परिपीड़न क्षणम दयिता दामच मुक्ता बर्ह कुंशी कृत्यम हृदयम कुरु मानिचरानुकृतं भवं सतत शिव शंकर हर हर में हर दुरितम। कलश तथा अन्य देवताओं पर फूल चढ़ाए। गणपति कलश मंगलम देवता वयम भगवते भवाय देवाय शर्वाय देवाय रुद्राय देवाय उर्गाय देवाय पशुपते देवे पार्वती सहिताय परमेश्वराय। चलो चलो कर पढ़ो। पूर्वे ओम ह्रीं श्रीं देवी पुत्र वटुकनाथाय समस्त शिवरात्रि देवता वयम चामरम परिकल्पयामि नमः। वटुक देव तथा अन्य देवों पर फूलों का छत्रिय फूल चढ़ाए। कांडात कांडात परोहन्ति पुरुष पुरुष स्त्री एवं नो ध्रुवे पृथुनु सहस्रेण शतेन च। गणपति कलश देवता वयं भवाय देवाय पार्वती सहिताय परमेश्वराय पूर्वे ओम इहि देवी पुत्र वटुकनाथाय समस्त शिवरात्रि देवता वयं छत्र परिकल्पयामि नमः। शीशा शीशा है ना? शीशा दिखाना है ना? हाँ। ऐसे अनु। चलो, हाथ दिखाती है मुझे। अच्छा। चलो। तत्सुर देवहितम।